विश्वरूपाः पशवो वदन्ति सानो मन्द्रे शमोर्जन्दुहानाधेनर्वागस्मानुपशुष्टुतैतो कन्यावाणी हिरण्यगर्भाभ्यां नमः भारती वायुभ्यां नमः उमामहेश्वराभ्यां नमः शुचिपुरन्दराभ्यां नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः स्थानदेवताभ्यो नमः वास्तुदेवताभ्याय स्वाहा ओं माधवाय स्वाहा ओं गोविंदाय नमः ओं विष्णवे नमः ओं मधुसूदनाय नमः ओं त्रिविक्रमाय नमः ओं वामनाय नमः ओं श्रीधराय नमः ओं ऋषिकेशाय नमः ओं पद्मनाभाय नमः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् मापूज्यदृशामृतं ब्रह्म कौण्डिन्य गोत्रोद्भवस्य भीमसेनराव नामधेयस्य तद्धर्मपत्न्याः रेखाबाई नाम्न्याः चिरञ्जीवी सुषमीन्द्र नामधेयस्य राधम्म नाम्न्याः सह कुटुम्बानां यजमानस्य जमदग्निगोत्रोद्भवस्य मुकुन्दाचार्य नामधेयस्य तद्धर्मपत्न्याः लताबाई नाम्न्याः चिरञ्जीवी श्रीनिधि नामधेयस्य चिरञ्जीवी श्रीविद्यानाम्न्याः सह कुटुम्बानां श्रीमन्महागणाधिपतिपूजनं च करिष्ये तदङ्कलशाम्बुसमाश्रिता अत्र गायत्री सावित्री शान्तिः पुष्टिकरी तथा आयान्तु देवपूजार्थम् अभिषेकार्थं च सिद्धये गङ्गे च श्रीमन्महाशिवरों कलोपहार नैवेद्यं समर्पयामि महार्कं माधवं सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा कार्यं मे सिद्धिमायातु प्रसन्ने त्वयि विघ्नानि नाशमायान्तु सर्वाणि सुरनायका कलशेषु धावति पवित्रे परिषिच्यते उक्तैर्यज्ञेषु वर्धते इमं मे गङ्गे यमुने सरस्वति शतद्रिस्तोमोषजदापादृशान्ति पुष्टिकरी तथा आयान्तु यजमानस्य दुरितक्षयकारकाः सर्वे समुद्रा सरितस्तीर्थानि जलदानदाः आयान्तु यजमानस्य आयुष्काम्यात् ऋषे एव वाजे शिशुमतीरपीत्या सर्वदोरस्य कुने भद्रमापाद विश्वदोरस्य कुने नोऽस्तु अनुराधान्नभिषा वर्धयन्तः शतञ्जीवेव शरदस्य वीराः त्रीणि त्रीणि वै देवानां वृद्धानि त्रीणि छन्दांसि त्रीणि समभवन्ति सत्यात् हमावन्तु देवस्य त्वासविदुप्राशवे देवो विष्णरो नष्टुप विष्णरोपवेशने विनियोगः ओम् अहं वर्ष्मसजातानां विद्युदामि वसूत्यः इदं तमधितिष्ठामि यो मातश्चापि दासति इति उदगग्रे विष्णरोपवेशयामि पूर्ववन्यमपरमन्यं पादावने निजे देवारास्तस्य गुप्त्या अभयस्यावरुध्यया पप्पादावने इति केशवनारायण माधव गोविंद विराजो दोहमस्मि नानाविध परिमलपत्र पुष्पाक्षतान् समर्पयामि नमस्करोमि नमस्तु तेजः यज्ञो भवेत् धारणमुहूर्तस्तु मुहूर्तोऽस्तु ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं ध्रुवमहाराजवर्मण प्रपौत्राय यदुमहाराजवर्मण पौत्राय वसुदेव महाराजवर्मण पुत्राय श्री श्रीनिवासवर्मणे साक्षात् नारायणाय वरार्पयामि हरि ओम वक्पये साधये सर्वमेतदमङ्गलोकमिदमोच सर्वं तन्नो नक्षत्रमहिलिर्विदित्यादिर्बन्धेषु बध्यमेवधान लक्ष्मीनारायण ध्यानात् सावधान ब्रह्मावाणीर्यं मधुरिमां तदेवस्यात् सौभाग्यमस्मै दत्त्वाजातास्तं विपरेण माङ्गल्यं तन्तुनानेन जगज्जीवनाय महाराज महाधिपत्यमयं समन्तवर्य ईशात् सार्वभौमः सार्वायुषः आन्तादापरार्था पृथिवी समुद्रपर्यन्ताय एकराणिति तदप्रेषश्लोको विहितो मरुतः परिवेष्टारो मरुत्वस्यावसनग्रहे आयुष्यतस्य कामप्रेर्विश्वे देव
काचीदविभा विश्व्या विदते मात्वास्येन उद्वदेन्मासु पर्णो मात्वा विददिषुमान् धीरो अस्ता पितृयामनुप्रदिशङ्कनिक्रदत्सु मङ्गलो भद्रवादी कार्तिकमासे कृष्णपक्षे षष्ठम्यां तिथौ भानुवासरयुक्तायां शुभनक्षत्रशुभयोग शुभकर्ण जयमङ्गलविशेषणविशिष्टायां शुभतिथौ यजमानस्य गोत्रोद्भवस्य भीमसेनराव नामधेयस्य तद्धर्मपत्न्याः रेखाबाई नाम्न्याः चिरञ्जीवी सुषमीन्द्रनामधेयस्य राधम्मनाम्न्याः सह कुटुम्बानां यजमानस्य नामधेयस्य तद्धर्मपत्न्याः लताबाई नाम्न्याः चिरञ्जीवी श्रीनिधि नामधेयस्य चिरञ्जीवी श्रीविद्यानाम्न्याः यजमानस्य कौण्डिन्यगोत्रोद्भवस्य वेङ्कोबराव नामधेयस्य तद्धर्मपत्न्याः निर्मलाबाई नाम्न्याः चिरञ्जीवी चैतन्यकृष्णनामधेयस्य तद्धर्मपत्न्याः सिन्धूरी नाम्न्याः लक्ष्मीबाई नाम्न्याः सह कुटुम्ब श्रीनिवासं भजे निशं ब्रह्मरुद्रादिवन्द्यं त्वां भजे वेङ्कटनायकं निवारयस्वानिष्ठान् सहस्रतेन सहस्वदा मन्युरिन्द्रो मन्युरेवासा देवो मन्युरोहोता वरुणो जातवेदाः मन्यं विषायीलते मानुषीर्यामेहि अयन्ते अस्म्युपमेहर्वाङ्ग्रादिचीनः साहुरे विश्वधायः मन्यो समाकृतमस्मभ्यो दत्तां वरुणस्य मन्योः भियन्दधाना हृदाय शुषत्रावः पराजितासो अपनिलायन्दाम्बो भद्राचलवासा सुमहासा श्रीराम भवसागर तारक शुभनाम भद्राचलवासा धूलितो बंडराईने कलिकिगा माटिनाవు నీ శరణములు నిగమాంచయము నీతికి మూలం నీరజ నయనాభిరా